गणेशपुराणं क्रीडाखण्ड त्रयस्त्रिंशोऽध्यायः। कीर्थे मृत्यशरीरात् युवकोत्पत्तिः। कवाच एवं सानुदिनं पूज्य तुष्टावतं विनायकम्। एकस्मिन् दिवसे तस्याः सख्यो दुर्वार्तमाययोः। शुक्रमासवशान्नापुः क्वापि दूर्वाङ्कुरांशुभान्। शमीपत्राणि भूयांसि गृहीत्वा तु तदन्तिकम्। अययो परमश्रान्त दुर्वाभावं न्यवेदयन्। शमीपत्रे पुपूजैनं सर्वोपचारपूर्वकम्। दूर्वां विना निराहारात् तिष्ठत्सा नियमेरत। तस्य तुष्टिः पराजाता शमीपत्रै समर्पितैः। अशेत तत्पुरस्वप्नम् अपश्यत् सा महाद्भुतम्। अब्दान्ते सैव मूर्तिस्ताम् इमां वाचमुवाचः। वरं ददामि ते शुभ्रू शमीपत्रै सुतोषितः। सा नोवाच यदा किञ्चित् कीर्ति सा तां पुनर्जगौ। मूर्तिरुवाच वश्यस्ते भविता कान्त भोगाश्वानेकशुभाः। त्वद्भक्तिनिरतः पुत्र भविष्यति महाबलः। क्षिप्रप्रसादानेत्येवं कुरु नामस्य सुन्दरम्। तुर्येऽब्देस्य विषान्मृत्युर्भविष्यति पुनक्षणात्। गृत्समदो द्विजोभेत्यं पुनस्तं जीवयिष्यति। राज्यकर्ता चिरायुश्च धर्मशीलो भविष्यति। इदं स्तोत्रं पठेत् यस्तु मम सन्तोषकारणम्। तस्य वश्यो भवेद् राजा किमन्यप्राकृतो जनः। पुत्रवान् धनसम्पन्नो वेदाङ्गपारगः। बुद्धिश्च वर्धते तस्य मेधावृद्धिर्भवेद् दृढा। वाञ्छितान् लभते सोऽर्थांस्त्रिसन्ध्यं य पठेदिदम्। मम भक्तिर्दृढा तस्य मोक्षश्चान्ते भविष्यति। एवं दत्त्वा वरान् स्वप्ने सद्देवोऽपि दधेक्षणात्। जागृता सा शृणयना विस्मितमानसेवधत्। दीनानाथेन महते कृपामयी नियोजिता। अनुग्रहो महान् मह्यं यद्दत्तं दर्शनं स्वयं। विनायकेन देवेन पाविता परमादरात्। अद्याहं तेन देवेन सर्वभूतानुकम्पिना। इयमेव परासिद्धिरिदमेव तपःफलम्। अयमेव परो लाभो यदवोचन्मया सह। कवाच ततः प्रभाते स्नाता सा परमानन्दनिर्भरा। पुपूज परया भक्त्या गणेशं वरदं शुभम्। समाप्य नियमं मूर्तिं पूर्वस्थाने न्यवेशयत्।
पुरोहितं समानीय पूजयामास भक्तितः गणेशं मनसा ध्यात्वा वदन्ति नाममालिकाम् स्मरन्ते तद्वरान् कीर्तिः समयं च प्रतीक्षति ततः कालेन महता प्रभासा निष्प्रभाभवत् रक्तपित्तवती जाता प्रारब्धाधीश्वरेच्छया करपादौ च नासा च तस्याक्षरति नित्यशः अतिबीभत्सरूपां तां तत्याज मनसा पतिः न वक्ति नेक्षते ज्ञात्वा प्रयत्नान् निष्फलान् बहून् ततः कीर्तेर्गृहं यातस्तपसा सुन्दराकृतेः कृपया गणराजस्य स्वयं वश्यो भवच्च सः सगृहीत्वा करेतां तो मञ्चकं समोपानयत् चिक्रीडस्वेच्छया कीर्त्या तन्निष्टस्तत्परायणः न वियोगं क्षणं तस्याः सहते नृपसत्तमः सापि भोगान् अलङ्कारान् अनन्तान् बुभुजे सती सापि गर्भवती जाता कालेन सुशोभे सुतं शुभे मुहूर्ते राजासौ ददौ दानान्यनेकशः पुत्रजन्म प्रहृष्टः सन् ब्राह्मणेभ्यो यथार्हतः दिक्षु स्थाप्ये द्विजान् पच्च जातकर्म चकारसः क्षिप्रप्रसादनेत्येवं नाम चक्रे ततोऽस्यः तुतोषपुत्रं दृष्ट्वैव नानालङ्कारसंयुतम् अतिप्रीतिमतिकीर्तेरभवत्पुत्रदर्शनात् प्रभा च दुःखिता पुत्रं सपत्न्या वीक्ष्य सुन्दरम् एष एव भवेद् राजा ज्येष्ठपुत्रोऽयमित्युत दद्योदनं तु सविषं कीर्तिपुत्राय सा ददा स तु विह्वलतां यातो विवृत्तनयनक्षणात् प्रभैव च महाशब्दं कृत्वा रोदे ब्रोषातुरा तस्य शब्दं समाकर्ण्य कीर्तिस्तमगमत्तदा तमोदन्तं सापतये न्यवेदयत सादरम् विषजोऽपि ददुस्तस्मा औषधानि नृपाज्ञया परीक्ष्य विषबाधां ते तस्मै राज्ञे न्यवेदयन् न गुणाय भवन्ति स्म नानामन्त्रौषधानि च प्रभातो चिकृता भर्त्रा निरस्ता दूरतो गृहात् कीर्तिस्तं गृह्य सखिभिः काननं यया नगराद्योजनं याति तावद् बालो ममारसः अङ्के कृत्वा तु तं बालं रुरोद शोकविह्वला मूर्छिता पतिता भूमौ लतेव वायुनेरिता च्युतालङ्करणाध्वस्त कङ्कणामस्तकाञ्चला क्षणेन किञ्चिदाश्वस्ता सस्मारद्विरदाननम् उत्पत्ते स्मरति बालचेष्टितं निघ्नति स्वहृत् दैवोत्तेनैव मार्गेण प्रययो मुनिसत्तमः नाम्नामृत्
समधः साधु नाम्ना घृत्समधः साधुः साक्षात् सूर्य इव परः गणेशभक्तप्रवरस्तपसां परमो निधिः सत्तस्थो करुणाविष्टः साकीर्ति प्रणनामतम् वाच श्वसति सातं गणनाथ प्रसादयः अयं बालो मम मृतो जीवयैनं तपोबलात् क्षिप्रप्रसादन इति नाम देवाज्ञया कृतम् सपत्न्या दुष्टभावेन विषमस्मै समर्पितम् ततोऽनेन समप्राप्ति मुने मरणमीदृशम् न सतां दर्शनं व्यर्थम् इति याचे तपोधन शरणं सन्त्यागं गेहन्ते साधवो जनाः शरणं सन्त्यागं गेहन्ते साधवो जनाः इति तस्य वचः श्रुत्वा मुहूर्तं ध्यानतत्परः अभवन्मुनिशार्दूलस्ततो घृत्समदो ब्रवीत् शृणु देवी प्रवक्ष्येऽहम् उपायं पुत्रजीवने अज्ञानतशमीपत्रे स्त्वया पूजे विनायकः तत्पुण्यमस्य हस्ते त्वमर्पयस्व ममाज्ञया तत्प्रसादादाशु सुत उत्थास्यति तवाधुना सा तु तद्वचनस्यान्ते कीर्तिर्हर्षसमन्विता ददौ तस्मै शमीपूजा सम्भवे पुण्यमुत्कटम् उत्तस्थो सुकुमारोऽस्य अमृतेऽनुक्षितो यथा सा तु हर्षान्मुने पादौ ववन्दे शिरसा पुनः उवाच तं मुनिं ज्ञातं कथं शम्या प्रपूजनम् मयीमानं वद मुने शमीपूजनसम्भवम् येन सञ्जीवितो बालो मुक्तश्च यमकिङ्करैः ज्ञात्वा तं चक्करिष्यामि नित्यं शम्या प्रपूजनम् येन वै बहुधा क्रूरा यमदूता दुरासदाः निरस्ता गणनाथस्य दूतैर्बहुरणाजिरे जीवयित्वा शिशुमिते गताधाम गजाननम् येन पुण्येन बालो मे विषं त्यक्त्वा सुखी पुनः स जीवन्नुत्थितशीघ्रं सुप्तोत्थित इव परः अतोऽहं परिपृच्छामि महीमानं शमीभवम् कवाच इति तद्वचनं श्रुत्वा प्रोचे घृत्समदस्तुताम् घृत्समदवाच उच्चारिते नाम्नि यस्याः कोटिपातकनाशनम् महीमानं हि कस्तस्याः साकल्येन वदेद्भुवि संक्षेपेण तु वक्ष्यामि महीमानं यथामति व्रतदानतपोभिश्च नानातीर्थनिषेवनैः पञ्चाग्निसाधनेरप्सो निवासैरेमकालिकैः न तत्फलमवाप्नोति यत्स्याच्छम्या प्रपूजने प्रातःकाले त्रिसन्ध्यं वा शमीं नित्यं स्मरेत्तु यः वन्दयेत् अर्चयेत् वापि भक्तिभावसमन्वितः ध्यात्वा गजाननं देवं तस्य तुष्टो विनायकः
ददाति वाञ्छितानर्थानन्ते मोक्षं न संशयः अत्राप्युदाहरन्तीमम् इतिहासं पुरातनम् नारदस्य च संवादं शक्रस्य च महात्मनः नारदस्य च संवादं शक्रस्य च महात्मनः इति श्रीगणेशपुराणे क्रीडाखण्डे बालसञ्जीवनं नाम 33 अध्यायः।